పిత సంగచ్చు యాత్ర కథమ్ సమ్య ఆసీ తాత భవాన్ కదా ముంబయిం ముంబీం ప్రోమవాసరే ప్రదనేవాన్ అనంతరం भवान् किं किं कृतवान् ततः मित्रस्य गृहं गतवान् तत्रैव स्नानमपि कृतवान् उपाहारम् खादितवान् ततः कुवेम्पु मन्दिरम् गतवान् किं भवान् एकः एव गतवान् नैव मम मित्रम् अहं च गतवन्तौ कार्यक्रमः न आरब्धः आसीत् कार्यक्रमः दशवादने आरब्धः श्यामला प्रार्थनां गीतवती स्वागतानन्तरं मम भाषणम् आसीत् अहं कृतवान् अध्यक्षः मां श्लाघितवान् जनाः उच्चैः हर्षोद्गारं कृतवन्तः करताडनमपि कृतवन्तः अधिकारी आगामिवर्षे अपि सम्मेलनं प्रति आगमनाय प्रार्थितवान् सार्धैकादश दशवादने कार्यक्रमः समाप्तः अन्ते महिलाः वन्दे मातरं गीतवत्यः पुनः मित्रस्य गृहं किं न भवान् गतवान् कुवेम्पु मन्दिरतः तस्य गृहं बहु दूरे अस्ति अतः अहं साक्षात् याननिस्थानकं गतवान् तत्र मम वयस्यौ मिलितवन्तौ बहुकालं वयं सम्भाषणं कृतवन्तः ततः मध्याह्ने त्रिवादने अहं प्रस्थितवान् अस्तु स्नानं करोतु भोजनं करोतु కంచిత్ కాలం విశ్రామం స్వీకరోతు అస్తు తాత